अनन्ताय नमः आय नमः सोमाय नमः कुबेराय नमः धर्माय नमः ज्ञानाय ज्ञानाय पीडिताय नमः कुर्मासनेऽग्नियुगं पृथिवीत्वां कृता लोका देवीत्वा कृष्णां कृता श्वेतमां धारये देवीमासनं कुर्मासनेतनां कुर्मासनाय कुर्मासनाय गन्धं पुष्पं पूर्वाचिताय हिरण्यो गर्भगर्भस्ताविधेय ॐ आपो इष्टमयो भवतामूर्धधातुने महीरणाय चैतुते नमः भगवते वासुदेवाय नमः। ॐ आसनं देवी देवी संरत्नपीठं समास्थिता पद्मपरिपरिकल्पितं देवं आसनं प्रतिगृह्यता। ॐ घोरसे भूमिरसे दिग्रसे विश्वछायां विश्वं भवनस्यं तरस्ते पृथिवीजत्वां पृथिविद्रोः पृथिव्रमाहीशीलं नमसे देवैदेवं धेनुहीनं यज्ञनं जगपते नादिग्रकलसं महत्त्वं मंदाकिनी जदबारी।